वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वकर्माणि कुर्वीत प्रणिपत्येष्टदेवताम् इति धिया समुचितेष्टदेवतां प्रणम्य प्रेक्षकान् सर्वान् यथायोग्यम् अभिवन्द्य च मयङ्कपदाभिधोऽहं भारतीयज्ञानपरम्परायां कामशास्त्रमिति विषयमवलम्ब्य कानिचन वचनानि उदञ्चयामि। धर्मार्थकामाः सममेव सेव्याः। यथा बुद्धेः प्रसन्नतायै धर्मस्य महत्त्वं, यथा वा शरीरस्य सक्रियतायै अर्थस्य प्रयोजनं, तथैव मनसः विशदतायै कामस्य आवश्यकता भवति। काम्यते इति कामः विषयेन्द्रिय संपर्कजन्य मानसिकप्रीतिः कामः इति। यथोक्तम् इन्द्रियाणां च पञ्चानां मनसो हृदयस्य च विषये वर्तमानानां या प्रीतिरुपजायते स कामः इति मे बुद्धिः कर्मणां फलमुत्तमम्। आचार्य मल्लनागोऽपि वक्ति श्रोत्रत्वचक्षुर्जिह्वाघ्राणानाम् आत्मसंयुक्तेन मनसाधिष्ठितानां स्वेषु स्वेषु विषयेष्वानुकूल्यतः प्रवृत्तिः कामः इति। अर्थात् पंच ज्ञानेन्द्रियैः सह मनसारोपितस्तेषु स्वस्वानुकूलविषयेषु प्रवृत्तिः कामत्वेन अभिधीयते। कामपरिभाषकः अपरोप्येकः श्लोकः प्राप्यते। स्त्रीषु जातो मनुष्याणां स्त्रीणां पुरुषेषु वा परस्परकृतः स्नेहः काम इत्यभिधीयते। कामः रतेः अपरपर्यायः। रतिं विमर्शता साहित्यदर्पणकारेण विश्वनाथेन उच्यते रतिः मनोनुकूले मनसः प्रवणायितमिति। अथ च पृथग्रूपेणावस्थितस्येन्द्रियद्वितयस्य स्वकीयाधिष्ठातृदेवतया सह साङ्कर्येण एकस्वरूपकरणं रतिरिति। सामान्यकामं परिभाष्य आचार्येण वात्स्यायनेन विशिष्टः कामः परिभाष्यते। स्पर्शविशेषविषयात्वस्याभिमानिक सुखानुविद्धा फलवत्यर्थप्रतीतिः प्राधान्यात् कामः इति। कामः पुरुषार्थेष्वन्यतमः। जीवनस्य पूर्णतायै कामोऽपि नितान्तमेवापेक्षितः। यथा धर्मत्यागे बुद्धिः क्षीयते, यथा वा धनत्यागे शरीरं नश्यति, तथैव कामत्यागे मनः विशीरति, येन सर्वमपि कार्यजातम् अवरुद्धं भवति। कामविषयेऽपि वेदेषु भारतीयज्ञानपरम्परायां बहुत्र बहुक्तं दृश्यते। यथा ऋग्वेदस्य 10मे मण्डले नासदीयसूक्ते कामस्तदग्रे समवर्तताधि मनसोरेतः प्रथमं यदासीत्, तथैव यजुर्वेदे कोदात् कस्मादात् कामोदात् कामायादात् कामोदातः कामा प्रतिगृहीता कामैतत्ते। अथर्वेदेऽपि वाजिनां कामाय पिकः कामो यज्ञे प्रथमो नैनं देवा आपुः। एवमेव ब्राह्मणसाहित्येऽपि कामविषये प्रतिपादितमस्ति यत् काम एवम् अनन्तप्रेरकः इति। यतः तैत्तरीयब्राह्मणे समुद्र इव हि कामः नैव हि कामस्यान्तोऽस्ति न समुद्रस्य। उपनिषत्स्वपि कामविषये तत्र उक्तमेव। छान्दोग्ये यथा अन्योन्यस्य सर्वान् कामान् आयत्तो वे एवमेव स्मृतिसाहित्येऽप्युक्तम् अकामस्य क्रिया काचित् दृश्यते नैव करिचित् यद्यद्धि कुरुते जन्तुस्तत्तत् कामस्य चेष्टितमिति। महाभारते रामायणेऽपि कामस्य चर्चा परिलक्ष्यते एव, दृश्यते एव। धर्मार्थकामाः सममेव सेव्याः यो ह्येकसक्तः स नरो जघन्यः। नाकामः कामयत्यर्थः नाकामो धर्ममृक्षति नाकामः कामयानोऽस्ति तत्कामो
विशिष्यते, तस्मात् कामो विशिष्यते इति। इदानीं सामान्येन कामपरम्परा संक्षेपेण प्रस्तूयते। लोकोपकाराय अत्र खलु सृष्टिसर्जकेन प्रजापतिना अशेषजगत्कार्यनिर्वहणाय सृष्टेः विकासाय च अघटितघटनापटीयसीं मायाम् अङ्गीकृत्य रतीत्याख्यं विशिष्टं शास्त्रं समजनि। तदनु गच्छता कालेन प्रज्ञावद्भिः ऋषिभिः अस्य विशिष्टशास्त्रस्य लोकोपयोगित्वं वीक्ष्य विषयेऽस्मिन् ग्रन्थाः रचिताः। अस्य प्रमाणं मल्लनागवात्स्यायनशास्त्रमेव। प्रजापतिर्हि प्रजाः सृष्ट्वा तासां स्थितिनिबन्धनं त्रिवर्गस्य साधनमध्यायानां शतसहस्रेणाग्रे प्रोवाच इति। प्रजापत्युत्पादितप्रपञ्चस्य एकभागमादाय आचार्यस्वायम्भुवमनुः धर्मशास्त्रं चकार। तस्याः एव महाकथायाः अंशमेकमादाय देवगुरुः बृहस्पतिः अर्थशास्त्राधिकरणं चकार। अथ च तस्मादेव बृहत्तमात् ग्रन्थात् महादेवानुचरः नन्दी कामशास्त्रीयं विषयं निष्कास्य कामशास्त्राधिकरणं निर्मितवान्। एवं सर्वप्रथमं कामशास्त्रस्य परम्परायाः सूत्रपातोऽभूत्। कामसूत्रेऽपि वर्णितमस्ति महादेवानुचरश्च नन्दी सहस्रेणाध्यायानां पृथक् कामशास्त्रं प्रोवाचिति। कामसूत्रस्य प्रसिद्धः टीकाकारः यशोधरोऽपि वक्ति। तथा हि श्रूयते दिव्यसहस्रवर्षम् उमया सह सुरतसुखम् अनुभवति महादेवे वासगृहद्वारगतो नन्दी कामसूत्रं प्रोवाच इति। तत्पश्चात् कालान्तरे आचार्य नन्द्युत्पादितसहस्राध्याय समन्वितकामशास्त्रात् कामोपयोगिसारतत्त्वं गृहीत्वा उद्दालकमुनेः सन्ततिः श्वेतकेतुनामाभिधः 500 संक्षिप्य सम्पादितवान्। तदेव तु 5 अध्यायशतैः औद्दालकैः श्वेतकेतुः संक्षिक्षेपयति कामसूत्रवचनात्। तत्पश्चात् क्रमेण पाञ्चालेन बाभ्रव्येन विशिष्टस्वरूपं कामशास्त्रस्य दत्तम्। एतेन आचार्येण श्वेतकेतुप्रणीतकामशास्त्रं सुसम्पाद्य साधारण सांप्रयोगिक कन्या संप्रयुक्तक भार्याधिकारिक पारदारिक वैशिक औपनिषदिकाख्येषु 7 प्रकरणेषु सार्धैकशताध्यायेषु च सम्यक् विहितम्। यथा तदेव हि पुनरर्ध्येनाध्यायशतेन साधारण सांप्रयोगिक कन्या संप्रयुक्तक भार्याधिकारिक पारदारिक वैशिक औपनिषदिकैः 7 अधिकरणैः बाभ्रव्यः पाञ्चालः संक्षिप्येति कामसूत्रवचनात्। अतः परम् आचार्य बाभ्रव्योत्परान्तं कामशास्त्रीयग्रन्थपरम्परा एकविषयानुगामिनी अभूत्। प्राप्त सूचनानुसारेण पाटलिपुत्रस्थः माथुरब्राह्मणः आचार्यः दत्तकः पाटलिपुत्रस्थगणिकानाम् अनुरोधेन बाभ्रव्यग्रन्थस्य 6ठम् अधिकरणं गणिकाभ्यः पृथक् चकार। तस्य 6ठं वैशिकम् अधिकरणं पाटलिपुत्रकाणां गणिकानां नियोगात् दत्तकः पृथक् चकार इति कामसूत्रवचनम् एव प्रमाणम्। कामसूत्रानुसारं चारायणेनापि साधारणाधिकरणम् अधिकृत्य कामशास्त्रीयस्य स्वतन्त्रग्रन्थस्य प्रणयनं चकार। तत्प्रसङ्गात् चारायणः साधारणम् अधिकरणं प्रोवाच। कामसूत्रप्राप्तविवरणेन घोटकमुखाचार्यः श्वेतकेतुप्रणीतकन्यासंप्रयुक्तकमधिकरणमाधृत्य स्वतन्त्रग्रन्थस्य प्रणयनं चकार। घोटकमुखः कन्यासंप्रयुक्तकमिति। तत्पश्चात् सुवर्णनाभाख्यः आचार्यः सांप्रयोगिकं सर्वप्रसिद्धम् अधिकरणम् आधारीकृत्य पृथक् एव शब्दराशिं बभाण। अथानन्तरं
बाभ्रव्यपाञ्चालसम्पादितस्य कामसूत्रस्य पञ्चमाधिकरणमधिकृत्य विशेषतत्त्वानां सङ्ग्रहणेन नवीनस्वरूपं च प्रदाय स्वतन्त्रं पारदारिकतन्त्रं नामकं नवीनं ग्रन्थं निर्मितवान्। गोणिकापुत्रः पारदारिकमिति कामसूत्रवचनात्। ततः बाभ्रव्यपाञ्चालकृतकामसूत्रस्य औपनिषदिकाधिकरणख्यम् अधिकरणमादाय कुचुमारेण नवीनस्वरूपेण स्वतन्त्रतया औपनिषदिकतन्त्रस्य रचना अकारी। कुचुमार औपनिषदिकमिति। अतः परं सर्वप्रसिद्धः आचार्यः आचार्यमल्लनागवात्स्यायनः, तस्य रचना कामसूत्रमिति। वात्स्यायनप्रणीतोऽयं ग्रन्थः सप्ताधिकरणात्मकः। तत्र हि अध्यायाः 64 प्रकरणानि च। ग्रन्थेऽस्मिन् यशोधरस्य जयमङ्गलाख्या टीका सर्वातिशायित्वेन विलसति। वात्स्यायनविषये पण्डिताः नैकमत्यं भजन्ते। तत्र हि त्रयो वात्स्यायनाः दृश्यन्ते: न्यायसूत्रभाष्यकृत् वात्स्यायनः, कौटिल्यश्च वात्स्यायनः, कामसूत्रकृत् वात्स्यायनश्च। केचित् त्रीन् एव एकमेव स्वीकुर्वन्ति, केचित् तान् पृथगेव मन्यन्ते। प्रमाणमपि लभ्यते अभिधा अन्नचिन्तामण्यादौ। विष्णुगुप्तस्तु कौटिल्यश्चाणक्यो द्रामिलो गुलः, वात्स्यायनो मल्लनागः पक्षिलस्वामिनावपि। वैजयन्तीकोशेऽपि अस्ति वात्स्यायनस्तु कौटिल्यो विष्णुगुप्तो वराणकः द्रामिलः पक्षिलस्वामी मल्लनागो बलोऽपि च। नाममल्लिकायामस्ति कात्यायनस्तु कौटिल्यो विष्णुगुप्तो वराणकः द्रामिलः पक्षिलस्वामी मल्लनागो गुलोऽपि च इति। यद्यपि प्रश्नेऽस्मिन् निर्णायकं प्रमाणं तु नैवोपलभ्यते, किन्तु परम्परया स्वविवेकेन वा वयमपि तान् पृथगेव मन्यामहे। कामसूत्रकारः वात्स्यायनः मल्लनागाख्यः यथा यशोधरः अपि जयमङ्गलायां वक्ति, तमुपायमाचिक्यासुः आचार्यमल्लनागः पूर्वाचार्यमतानुसारेण शास्त्रविदं प्रणीतवानिति। वासवदत्तायामपि लिखितमस्ति यत् कामसूत्रविन्यास इव मल्लनागघटितकान्तारसामोदः इति। अयञ्च वात्स्यायनः आर्षपरम्पराक्रमीयातेन अनेन कदापि विक्रम अन्तर्वर्तिना नैव भाव्यम्। अस्य भाषिकसङ्घटनापि निर्दिशति यद्वयं कौटिल्यसमकालीनो वा तदनन्तर निकटकालवर्ती वा सम्भवति। सामान्यतः कालिदास अश्वघोषादयः वात्स्यायनीयं कामसूत्रम् अनुवदतः। अपरश्च विष्णुगुप्ताभिधः वात्स्यायनः अर्थशास्त्रकर्ता, मल्लनागपूर्ववर्ती चन्द्रगुप्त प्रधानमन्त्री। तृतीयस्तु वात्स्यायनो गौतमसूत्रभाष्य कृत् विक्रमानन्तरनिकटवर्ती कालभवः, यतः स पतञ्जलिमनुसरति इति। एतदतिरिक्तं दामोदरगुप्तस्य कुट्टनीमतं, क्षेमेन्द्रस्य कामकलाविलासः, ज्योतिरीश्वरस्य पञ्चसायकः, लोकस्य रतिरहस्यं, जयदेवस्य रतिमञ्जरी, कल्याणमल्लस्य अनङ्गरङ्गः, नागार्जुनस्य रतिशास्त्रं, कामरत्नं, मन्मथसंहिता, कामकुञ्जलता, पौरूरवसमनसिजसूत्रं, कामप्रकाशः, नागरवल्लभः, स्मरदीपिका चेति प्रभृतिग्रन्थाः कामशास्त्रीयाः, यैः समभूय कामशास्त्रसाहित्यं समृद्धं कृतम्। एतावदेव उक्त्वा मल्लनाग अनुस्मरन् स्वकार्यात् विरमामि। रक्षन् धर्मार्थकामानां स्थितिं स्वां लोकवर्तिनीम्, अस्य शास्त्रस्य तत्त्वज्ञः भवत्येव जितेन्द्रियः। तावत् सर्वेभ्यो नमो नमः, प्रणामाः।